शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरा शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपुविष्टुम्बिकानाथः श्रीकण्ठो भक्तवत्सलः। भव सर्व स्त्रीलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तच्च मृगापाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रीपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः। सामप्रिय सर्वमय त्रयमूर्ति अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः। हवियज्ञमया सोमः पञ्चवक्त्र सदाशिवः विश्वेश्वरो वीरभद्रो गणनादः प्रजापतिः। हिरण्यरेता दुर्दर्शो गिरीशो गिरीशो नगः भुजङ्गभूषणो भर्गो गिरिधन्व गिरिप्रियः। कृत्तिवासाः पुरारातिर्भगवान् प्रमदाधिपः मृत्युञ्जया सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः। व्योमकेशो महासेन जनकच्चारुविक्रमः रुद्रो भूतपतिः स्थाणु अहिर्बुद्ध्यो दिगम्बरः। अष्टमूर्ति अनेकात्मा सात्विकशुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचकः। मृडः पशुपतिर्देवो महादेव अव्ययो हरिः पूषदन्तिभिः अव्यग्रो दक्षध्वर हरो हरः। भगनेत्रिभिः अव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः। एवं श्रीशम्भुदेवस्य नाम्ना अष्टोत्तरं शतम्। इति श्रीशिव अष्टोत्तरशतनामस्तोत्ररत्नं समाप्तम्।